नमो नमः। अस्माकं आलोचनायाः विषयः अस्ति आत्मनः प्रतिकूलानि परेशान्न समाचरेत्। यत् आत्मनः कृते कल्याणकरं न भवति, यत् आत्मनः कृते विरोधकारकं भवति, विरोधी भवति, तत् अस्माभिः न आचरणीयम्। यदि आत्मनः कृते किञ्चित् अहितकरं भवति तदपि अन्येषां कृते अहितकरं भविष्यति। अतः एतत् सम्यक्तया विचार्य चिन्तयित्वा अस्माभिः अननुकूलं कार्यम् अहितं कार्यं यत् आत्मनः कृते सुष्ठु लगति तत् अन्येषां कृते कदापि न आचरणीयम्। यदि करिष्यते तर्हि अनर्थं भविष्यति। अतः एवं न करणीयमिति कथितमस्ति। सुभाषितरत्नखण्डमञ्जुषायाङ्गपि अस्मिन् सन्दर्भे एकः श्लोकः कथितमस्ति, एकः गृहीतांशः कथितमस्ति। परहितनिरतानाम् आदरो नात्मकार्ये। परहितनिरतानां ये परेषां हिते एव निरताः सन्ति, ये जनाः अन्येषां कल्याणेन एव व्यस्ताः भवन्ति ते आत्मनः कार्ये आत्मकार्ये आत्मनः कार्ये स्वकीयस्य कार्ये आदरभावं नैव पोषयन्ति। अर्थात् सज्जनाः आत्मकार्यं न निरीक्ष्य अन्येषां कृते कार्यं कुर्वन्ति। मया बहुवारं दृष्टमेतत्, पृष्टमपि अनुभूतं, कदाचित् न पृष्टं परन्तु अनुभूतम्। आत्मनः कार्यं न कृत्वा सन्यासिनः अन्येषां कृते गच्छन्ति, पुस्तकादिकं न लिखन्ति, किन्तु परहितकार्यमेव प्रथमं पश्यन्ति। अतः ते महान्तः सन्ति सन्यासिनः, ये अन्येषां कृते सर्वदा चिन्तयन्ति। परहितनिरतानाम् आदरः नात्मकार्ये, आत्मनः कार्ये आदरः नास्ति, परन्तु परेषां कल्याणार्थं कार्यं कुर्वन्ति। सन्यासिनः महात्मानः सन्ति, ते आत्मनः कार्यं न वीक्ष्य अन्येषां कृते कार्यं कुर्वन्ति। अर्थात् अस्माभिः अपि सन्यासिनः सद्गुणाः शिक्षितव्याः। यदि कश्चित् एतादृशः जनः भवति, आत्मकल्याणे आत्मकल्याणं न चिन्तयति, परेषां कल्याणं चिन्तयति, तदा स महान् अस्ति। एतादृशः महान् व्यक्ति स कदापि अन्येषां प्रतिकूलं न चिन्तयिष्यति। यः आत्मनः उपकारं न चिन्तयति स अन्येषाम् अहितं वा कथं चिन्तयेत्। एतदेव प्रामाणिकं वचनम्, अत्र प्रमाणरूपेण समागच्छति यत् अस्माभिः अन्येषाम् अहितं कार्यं कदापि न करणीयमिति। नमो नमः, नमो नमः।